अथ षष्ठोऽध्यायः सूत उवाच एवं निशम्य भगवान् देवर्षे जन्म कर्म च भूयः प्रप्रच्छ तं ब्रह्मन् व्यासः सत्यव्रतीसुतः व्यास उवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्टुभिस्तव वर्तमानो वयास्याद्यो ततः किमकरोद् भवान् सायं भुव कया वृत्या वर्तितं ते परं वयः कथं चेद मुदक्ष्राक्षिः काले प्राप्ते कलेवरं प्राकल्प विषयामेतां स्मृतिं ते सुरसत्तम नाजेस्य व्यवध्यात्काल एष सब निराकृतिः नारद उवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्टृभिर्मम वर्तमानो वयास्याद्यो तत एतदकारसम् एकात्मजा मे जननी योऽसिन्मूढा च किङ्करी मह्यात्मे जनन्यगतौ चक्रे स्नेहानुबन्धनं शाश्वतन्त्रा न कल्पासीत् योगक्षेमं ममेच्छति ईशस्य हि वशे लोको योषा दारुमयी यथा अहं च तद्ब्रह्मकुले ऊषीवांस्तदपेक्षया दिग्देशकालावुत्पन्नो बालकः पञ्चहायनः एकदा निर्गतां गेहात् दुहन्तीं निशिकाङ्पथि सर्पो दशत्पदास्पृष्टः कृपणां कालचोदितः तदा तदा हमीशस्य भक्तानां क्षमभीक्षतः अनुग्रहं मन्यमानः प्रातिष्ठां दिशमुत्तरां सीताञ्जनापदांस्तत्र पूरग्रामव्रजाकरान् खेट खर्वट बाटिश्च वन्यानुपवनानि च चित्रधातुर्विचित्रादिर्निभभग्नभुजद्रुमान् जलाशयाञ्छिवजलान् नलिनिः सूरसेवितः चित्रस्वयनिः पत्ररथैर्विभ्रमद्भ्रमरश्रियः नलवेणुशरसम्भः कुशकीचकगह्वरम् एक एवातियातोः मद्राक्षं विपिनं महत् घोरं प्रतिभयाकरं व्यालोलूकशिवाजिरं परिश्रान्तेन्द्रियात्माहं त्रिट्परितो बुभुक्षितः स्नात्वा पीत्वा हृदे नद्या उपस्पृष्टो गतश्रमः तस्मिन् निर्मनुजेरण्ये पिप्पलोपस्थ आस्थितः आत्मानात्मानमात्मास्थं यथा श्रुतमचिन्तयं ध्यायतश्चरणां भोजं भावनिर्जितचेतसा औत्कण्ठाश्रुकलाक्षस्य हृद्यासिन्मे शनैर्हरिः प्रेमातीर्भरनिर्भिन्न कुलकाङ्गोऽतिनिर्वृतः आनन्दसंप्लवे लीनो नापश्येमुभयं मुने रूपं भगवतो यत्यन् मनः कान्तं सुचापहम् अपश्यन् सहसोत्यस्थे वैक्लव्याद दुर्मना इव दिदृक्षस्तदहं भूयः प्रणिधाय मनोहृदि वीक्षमाणोऽपि नापश्य मवितृप्त इवातुरः एवं यतस्तं विजने मामाहागोचरे गिरां गम्भीरस्नक्षया वाच शुचः प्रसयमयन्निव हन्तास्मि जन्मनि भवान् माङ्मां द्रष्टुमिहार्हति अभिपक्ककषायाणां दुर्दशोऽहं तु योगिनां सकृत् यद्दर्शितं रूपमेतत् कामाय ते नघ मत्कामः सनके साधुः सर्वान् मुञ्चति हृच्छयान् सत्सेवया दीर्घया तेजा तामयी दृढामतिः हित्वा वद्यमिमं लोकं गन्ता मज्जन्मतामसि मतिर्मयी विबध्येयं न विपद्येत कर्हि चेत् प्रजासर्ग निरोधोऽपि स्मृतिश्च मदनुग्रहात् एतावदुक्तो परराम तन्महद् भूतं नवोलिङ्गमलिङ्गमीश्वरम् अहं च तस्मै महतां महीयसे सृष्णावनामं विददेऽनुकम्पितः नामान्यनन्तस्य हतत्रपः पठन् गुह्यानि भद्राणि कृतानि च स्मरन् गाम्भर्यटंस्कष्टमनागतस्प्रियः कालं प्रतिक्षन् विमदौ विमत्सरः एवं कृष्णमतिर्ब्रह्मन् न सक्तस्यामलात्मनः
कालः प्रादुरभृत्काले रडित सौदामणि यथा प्रयुज्यमाने महितां शुद्धां भागवतीं तनुम् आरभ्य कर्म निर्वाणो न्यप्यत् यत् पञ्चभौतिकः कल्पान्त इदमादाय सयानि भूस्युदन्वतः शीशयिष्योरनुप्राणं विविशेनन्तरहं विवोः सहस्रयुगपर्यन्ते उत्थायेदं शिश्रिक्षतः मरीचिर्निश्रारिषयः प्राणेभ्योऽहं च यज्ञिरे अन्तर्वहिश्च लोकांस्त्रीं पर्ये मास्कन्द्रित्रव्रतः अनुग्रहान् महाविष्णो रविघाता गतिः कचित् देवदत्तमिमावीणः स्मर ब्रह्माभिभूषितां मूर्छयित्वा हरिकथां गायमानश्चराम्यहं प्रगायतः सवीर्याणि तीर्थपादः प्रियश्रवः आहूत इव मे शीघ्रं दर्शनं याति चेतसि एतद्ध्यातु रचित्तानां मात्रास्पर्शेच्छया मुहुः भवसिन्धुप्लवो दृष्टो हरिचर्यानुवर्णनं यमादिभिर्योगपतेः कामालोभो हतो मुहुः मुकुन्द सेवया यद्वत् तथात्माद्धा न साम्यते सर्वं तदिदमाख्यातं यत्पृष्टोऽहं तया नघ जन्म कर्म रहस्यं मे भवतश्चात्मतोषणम् सूत उवाच एवं संभास्य भगवान् नारदो दासवीसुतम् आमंत्र वीणां रणयन् ययो जादृच्छिको मुनिः अहो देवर्षि धन्योऽयं यत्कीर्तिं सार्ङ्गधन्वनः गायन् मद्यान् मिदं तन्त्र्या रमायत्यातुरं जगत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे व्यास नारद संवादे षष्ठोऽध्यायः।